ప్రతి శుక్రవారం సాయంకాలం ఈ స్తోత్రాన్ని శ్రద్ధగా విని పఠించి భగవతి అనుగ్రహాన్ని పొందండి కళ్యాణాంద్రవదనా ప్రాణేశరనంది పూర్ణం పూర్ణతరాం పరేషమహిషీ పూర్ణామృతాస్వాదినీ सम्पूर्णां परमोत्तमामृतकलां विद्यावतीं भारती श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् श्री एकारादिसमस्तवर्णविविधाकारैकचिद्रूपिणीं चैतन्यात्मकचक्रराजनिलयाम् चंद्रांतारिणी भावा भाविवरा सभक्चितामी श्रीचक्रप्रिय बिंदुतर्पणपरा श्री परयोगी इतिपरि बृंदवुता स्वानन्दभूतं पराम् पश्यन्ति तनुमध्यमां विलसिनी श्रीवैखरीरूपिणी आत्मानात्मविचारिणीं विवर्गाम् विद्यां त्रिबीजात्मिकाम् श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं लक्ष्यालक्ष्यनिरीक्षणां निरुपमां रुद्राक्षमालाधरां त्र्यक्षद्धाकृतिदक्षवंशकलिकां दीर्घाक्षि भद्रा भद्रवर प्रदा भगवती भद्रेशर मुद्रिणी श्रीचक्रिय बिंदुतर्पणपरा श्रीराजराजेशी बिंदु भरितां ओंकारनादात्मिकां ब्रह्मानन्दघनोदरीं गुणवतीं ज्ञानेश्वरीं ज्ञानदाम् इच्छाज्ञानकृतिनीं महीं गतवतीं गन्धर्वसंसेवितां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् हर्षोन्मत्तसुवर्णपात्रभरितां पीनोन्नतां घूर्णितां हूङ्कारप्रियशब्दजालनिरतां सारस्वतोल्लासिनी सारासारविचारचारुचतुरां वर्णाश्रमाकारिणीं श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी सर्वेषाङ्गविहारिणीं सकरुणां सन्नादिनीं नादिनीं संयोगप्रियरूपिणीं प्रियपतीं प्रीतां प्रतापोन्नताम् सर्वान्तर्गतिशालिनी शिवतनो सन्दीपिनी दीपिनी श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी कर्माकर्मविवर्जिताम् कुलवतीं कर्मप्रदां कौलिनी कारुण्याम्बुधि सर्वकामनिरतां सिन्धुप्रियोल्लासिनीं पञ्चब्रह्मसनातनासनगतां गेयां सुयोगान्वितां श्रीचक्रप्रियबिन्दुदर्पणपरां श्रीराजराजेश्वरीं हस्त्युत्कुम्भनिभस्तनद्वितयतः पीतोन्नतादानताम् हाराद्याभरणां सुरेन्द्रविनुतां सृङ्गारपीठालयां योन्याकारयोनिमुद्रितकरां नित्यां नवार्णात्मिकां श्रीचक्रप्रियबिन्दुतर्पणपराम् श्रीराजराजेश्वरीम् लक्ष्मीलक्षणपूर्णभक्तवरदां लीलाविनोदस्थिताम् लाक्षारञ्जितपादपद्मयुगलां ब्रह्मेन्द्रसंसेवितां लोकालोकितलोककामजननी लोकाश्रयाकास्थितां श्रीचक्रप्रियबिन्दुतर्पणपराम् श्रीराजराजेश्वरी ह्रीङ्काराश्रितशङ्करप्रियतनुम् श्रीयोगपीठेश्वरीम् माङ्गल्यायुतपङ्कजाभनयनाम् माङ्गल्यसिद्धिप्रदाम् कारुण्येन विशेषिताङ्गसुमहालावन्यसंशोभिताम् श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी सर्वज्ञानकलावतीं सकरुणां सर्वेश्वरीं सर्वगाम् सत्यां स्वर्णमयीं सहस्रदलजा सत्वर्णवोपस्थिता सङ्गासङ्गविवर्जितां सुखकरीं बालार्ककोटिप्रभा श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरी कारिक्षान्तसुवर्णबिन्दुसुतनुम् सर्वाङ्गसंशोभिताम् नानावर्णविचित्रचित्रचरितां चित्र चातुर्यचिन्तामणी चित्रानन्दविधायिनीम् सुचपलां कूटत्रयाकारिणीम् श्रीचक्रप्रियबिन्दुतर्पणपराम् श्रीराजराजेश्वरी लक्ष्मीशानविधीन्द्रचन्द्रमकुटाद्यष्टाङ्गपीठाश्रिताम् सूर्येन्दुवग्निमयैकपीठनिलयाम् त्रिस्थाम् त्रिकोणेश्वरीम् गोप्त्रीं गर्वनिगर्वितां गगनगां गङ्गागणेशप्रियां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं ह्रीं कूटत्रयरूपिणीं समयिनीं संसारिणीं हंसिनी माचारपरायिणीं सुकुलजाम् बीजावतीं मुद्रिणीम् कामाक्षीं करुणार्धचित्तसहिताम् श्रीं श्रित्रिमूर्त्याम्बिकाम् श्रीचक्रप्रियबिन्दुतर्पणपराम् श्रीराजराजेश्वरीम् या विद्या शिवकेशवादिजननी या वै जगन्मोहिनी या ब्रह्मादिपिपीलिकान्तजगदानन्दैकसन्दायिनी या पञ्चप्रणवद्विरेफनलिनी या चित्कलामालिनी सा परदेवता भगवती श्रीराजराजेश्वरी सा परदेवता भगवती श्रीराजराजेश्वरी सा परदेवता भगवती श्रीराज